नमस्ते। सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। आगस्कारी पश्चात्तले युक्तान् जनान् निर्वाचनात् निरोद्धुम् अत्युच्चन्यायालयस्य निर्णयं विरुध्य केन्द्रीय सर्वकारः आजीवनान्तनिरोधनस्य स्थाने षड्वर्षपर्यन्तम् एव निरोधः इति अत्युच्चन्यायालये केन्द्रीयसर्वकारः वादमुखं प्रास्थौत्। सौदी अरेबिया राष्ट्रे दमां नौस्थानात् अत्यन्तं मादक औषधानि अधिकारिणः निगृहीतवन्तः। भक्ष्यवस्तुभिः साकम् अत्यन्तगोप्यरूपेण एव ते दृष्टाः। एकं सौदीवासिनम् अपरं जॉर्दानीवासिनं च रक्षिपुरुषैः निगृहीतौ। मादकवस्तूनाम् उपभोगं व्यापनं च अत्यन्तगौरव आगस्करमिति सौदी सर्वकारः कल्प्यते। धन्यवादः।